ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणम्। இவங்க ஆடியோ கொஞ்சம் மஃபில்டா இருக்கு. Yeah. Now? இப்போ பரவாயில்ல. மேபி என்னோட இன்டர்நெட் ப்ராப்ளம். Yeah. सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणम्। सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणम्. सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणम्. भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्। भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्. भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्. सः अपश्यत् प्रणिधानेन सन्ततेः स्तम्भकारणं. भावितात्मा भुवः भर्तुः अथ एनं प्रति अबोधयत्. प्रत्यबोधयत् इति एकः. प्रत्यबोधयत्. प्रत्यबोधयत्. अप्रमा नेक्स्ट. अपश्यत्. प्रत्यबोधयत् अपश्यत्. तर्हि प्रथमम् अपश्यत्. अपश्यत् कः अपश्यत्? सः अपश्यत्. सः किम् अपश्यत्? स्तम्भकारणम् अपश्यत्. कस्य स्तम्भकारणं? सन्ततेः स्तम्भकारणं. केन प्रणिधानेन. सः कथं भूतः? सः भर्तुः. सः कथं भूतः? प्रथमा विभक्ति. सः भुवः. भावितात्मा. भावितात्मा सः प्रणिधानेन सन्ततेः स्तम्भकारणम् अपश्यत्. ओके. अनन्तरं प्रत्यबोधयत्. कः कं प्रत्यबोधयत्? कं प्रत्यबोधयत्? एनं प्रत्यबोधयत्. अथ एनं प्रत्यबोधयत्. பின்னாடி ஃபர்ஸ்ட் வாக்கியத்திலேயே சந்ததேஹ அப்படின்னு சொன்னோமே. கஸ்ய சந்ததேஹ? भर्तुः सन्ततेः. कस्याः भर्तुः? भुवः भर्तुः. तर्हि भावितात्मा सः
प्रणिधानेन भुवः भर्तुः सन्ततेः स्तम्भकारणम् अपश्यत् अथ एनं प्रत्यबोधयत्। चल रहा? हाँ, भावितात्मा सह प्रणिधानेन भुवः भर्तुः सन्ततेः स्तम्भकारणम् अथ एनं प्रत्यबोधयत्। स्तम्भकारणम् अपश्यत्। स्तम्भकारणम् अपश्यत् अथ एनं प्रत्यबोधयत्। अथ एनं प्रत्यबोधयत्। So after the request from Dileepa, Vasishtha went into dhyana, the state of dhyana. Saha nama bhavitatma. Bhavitatma nama bhavitaha atma. Atma is now used in the sense of manas. So chittaikagriyena, ekagrita. Chittaikagriyena saha चित्तैकाग्रे विशिष्टः सः वशिष्ठः प्रणिधानेन नाम सः sorry so actually here small saha nama vasishtha he was bhavitatma, that is shuddha antahkarana son, so his antahkarana or with chitta shuddhi. So how is this chitta shuddhi achieved is by pranidhanam. Pranidhanam anna what is pranidhanam? Pranidhanam and the shabda enga varum endha sutrathil varum? Yoga sutra. Enge tapaswadhyaya appadi edha irukku tapaswadhyayeshwara pranidhanani kriya तप स्वाध्याय ईश्वर प्रणिधान ईश्वर प्रणिधानानि एन्न व्हाट आर दीस तपस्वाध्यायेश्वर प्रणिधानानि क्रियायोगः क्रियायोगः तर्हि ईश्वर प्रणिधानं नाम व्हाट इज प्रणिधानं चित्तैकाग्र्यम् ईश्वरे चित्तैकाग्र्यम्. So whatever you do, you see Ishvara in it, or you do it with Ishvara Arpana Buddhi, that is Pranidhana. So here Pranidhana is used in the sense of Chitta Ekagryam. So because of Chitta Ekagryam, he achieved the Shuddhantah Karanam, that is Chitta Shuddhi. Then Saha Bhuvaha Bhartuhu. Bhuvaha means Bhu Shabda. Bhuvaha Bhartuhu, the lord of this Prithvi. That means the kings, Santatehe, the progeny, no, white as progeny, Santatehe, Santanasya, Stambha Karanam. Stambha Karanam means the, what you call, the stoppage of obstacle or stoppage. Stambhanam nama, stopping also. Why is not, he is not having, progeny. He has seen that Stambha Karanam, the cause for it, he has seen it because of this dhyana. Atha enam pratyabodhayatu. After seeing that, he started atha, after that, enam nrupam nama rajanam pratyabodhayatu. He started telling, why this is happening to you. Why you are not having kids? What is the obstacle? In the following shlokas, he will be revealing. सह दकारान्त पुंलिंग तच्छब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपम् अपश्यत् दृशिर्धातोः लङ् लकारे प्रथमपुरुष एकवचनान्तं रूपं प्रणिधानेन अकारांत पुंलिंग प्रणिधान शब्द पुंलिंगम. What is the sutra? क्रिया विशेष not that sutra, yoga sutra.
நீ இப்போ சொன்ன சூத்திரம் என்ன? प्रणिधानानि. So you should have what? Presence of mind. Whatever you study, there should be some or the other vibhakti. Some vibhaktis are so evident that we can guess the lingam. So pranidhanayana. अकारान्त नपुंसकलिंग प्रणिधान शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं सन्ततेः इकारान्त स्त्रीलिंग इकारान्त स्त्रीलिंग सन्तति शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं स्तम्भकारणं अकारान्त पुंसकलिंग स्तंभकारण शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं भवितात्मा भावितात्मा नकारान्त पुंलिंग भावितात्मन् शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं भुवः ऊकारान्त स्त्रीलिंग भू ऊकारान्त स्त्रीलिंग भू शब्दस्य प्रथमा विभक्ति बहुवचनान्त प्रथमा विभक्ति बहुवचनान्तं இருந்தால் இங்கே எப்படி how will you do the अन्वयम? What was the meaning that I told for bhuvaha bhartuhu? षष्ठी. So by tomorrow भू शब्दம் சொல்ல முடியுமா? भूः भुवौ भुवः भुवं भुवौ भुवः भुवा भूभ्यां भूभिः भुवे भूभ्यां भूभ्यः भुवः भूभ्यां भूभ्यः भुवः भुवोः भुवां भुवि भुवोः भूषु हे भुव हे भूः हे भुवौ हे भुवः. भर्तुः भर्तुः उकारान्त स्त्रीलिंग ऋकारान्त स्त्रीलिंग भर्तुः அப்படின ஸ்திரீலிங்கமா? भर्ता அப்படினது ஸ்திரீலிங்கமா? இல்ல சார் पुंलिंगம். ऋकारान्त पुंलिंग भर्तृ शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपम् अथ अव्ययपदम् एनम् अव्ययपदम्. ओए எப்படி பா ஏனம் எப்படி ஏனம்னா தெரியல. ஏன் ओए एषः एतौ एतेः एनम् एतौ एनौ एतान् एनान् दकारान्त दकारान्तं वा? इदं शब्दः खलु? इदं मकारान्तः. मकारान्त पुंलिंग इदं शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं प्रत्यबोधयत्
प्रति इति उपसर्गपूर्वक बुध धातोः बुधावबोधने बुध लङ् लकारे प्रथमपुरुष एकवचनान्तम् लङ् लकारे प्रथमपुरुषे भावितात्मा भावितः आत्मा यस्य सः भावितात्मा तावदेव स्तम्भस्य कारणं स्तम्भकारणम् ओके रिसैट द श्लोक सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणं भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत् बोधमा